अस्मद्गुरुपरम्परायै नमो नमः. भगवदिति अंगिवर्क्योंदा अज्ञानेति अज्ञानकृतभेददर्शनम् किमियम् अज्ञानेति. पुनः सिंहावलोकितेन शंकरमतस्य उपदेशानुपपत्तिरूपं शास्त्रारंभ मूलघातमाह. शास्त्रारंभमूलं मूले एव घातः, मूले कुठारः इत्युच्यते खलु. तद्वत् तन्मते विद्यमान अनुपपत्तिं, काम् अनुपपत्तिम्, उपदेशानुपपत्तिरूपाम् अनुपपत्तिम् अत्र उपपादयति अज्ञान इति. तन्मते एव उपदेश अनुपपत्तिः. तन्मूल उपदेशादिव्यवहाराश्च न संगच्छते, न संगच्छन्ते. कुत्र? अज्ञानकृतभेददृष्टिवादे. भेददृष्टिः. अहं त्वम् एषः इत्यादि भेदाः न सन्ति, परन्तु स च भेदः अज्ञानकृतः. अतः अज्ञानकृतभेददृष्टिवादे उपदेशः उपदेशादिव्यवहाराः न संगच्छन्ते. कुतः? यत्तत् अज्ञानकृतं भेददर्शनम्. अतः अज्ञानकृतं भेददर्शनम् इति चेत् ज्ञानोपदेशे अज्ञानकृतं कथं भवेत्? उपदेशः एव न भवेत्, ज्ञानोपदेशः एव. अध्यात्मस्तरे पारमार्थिकस्तरे उपदेशः एव न भवेत्. अयं तु पारमार्थिकस्तरः एव अध्यात्मोपदेशः इति चेत्. अतः तन्मते उपदेशस्य अनुपपत्तिः. गुरुः शिष्याय उपदिशति इत्याकारकः उपदेशः एव न संगच्छते. वेदार्थसंग्रहेऽपि हेतुरुक्तम् एवं शास्त्रं मिथ्यं सर्वं मिथ्यम् इति. शास्त्रं मिथ्या, सर्वं मिथ्या, अहमपि मिथ्या, सोऽपि मिथ्या, तदपि मिथ्या इत्येवं रूपेण उच्यते चेत् कः कं प्रति उपदिशति? आचार्यः गुरुः शास्त्रस्य उपदेशं करोति इत्येतदेव न संगच्छते. अतः भवान् अद्वैतवादम् उपदिशति इत्यपि न सम्भवति. अतः तादृश उपदेश अनुपपत्तिं तन्मूल उपदेश अज्ञानकृतभेददर्शन आधारित उपदेश अनुपपत्तिं. भेददर्शनमेव अज्ञानकृतं चेत् तन्मूल उपदेशः न संगच्छते एव. कुतः इति चेत् सर्वम् अज्ञान तत्कार्यम्. अतः परं ब्रह्मकार्यमिति न, परं ब्रह्मगत अज्ञानेन एतत् सर्वं भेदः. प्रपञ्चः एव अज्ञानकार्यं. साक्षात् परं ब्रह्म स्वयं बहुधा एवं रूपेण व्याप्तो भवति इति न वदन्ति. स्वयं बहु भवति, स्वयं कार्यरूपेण अवतिष्ठते इति न. सः परमपुरुषः स्वकृत अज्ञानेन बहु भवति, कार्यरूपो भवति. अतः एतत् कार्यं निखिलमपि प्रपञ्चगतं भेदादिकम् अज्ञानकार्यम्. अज्ञानकृत तत्कार्यत्वात् उपदेशानुपपत्तिः. कुतः इति चेत् तद्वादे परमपुरुषस्य अज्ञानकार्यतया. परमपुरुषगत अज्ञानमेव प्रपञ्चरूपेण भवति. अज्ञानस्यैव इदं कार्यम्. परमपुरुषस्य परमार्थदृष्टेः परमपुरुषः कीदृशः? परमार्थदृष्ट्या सः एकः, अद्वितीयः, अशेषविशेषगुणोच्छिन्नः. एकः अपि विशेषणम्, एकमपि विशेषणं तस्मिन् नास्ति. निर्विशेष चिन्मात्रं परं ब्रह्म. तदेव परमपुरुषतत्त्वम्. अतः परमपुरुषः निर्विशेषः, कूटस्थरूपेण विद्यमानः,
नित्यचैतन्यः नित्यं चैतन्यरूपेण केवलं चैतन्यं तस्य आकारः चैतन्यं तस्य आकारः इति वक्तुं न शक्यते अन्यत् नास्ति खलु अन्यस्य कस्यापि किमपि अपरम् आकारादिकं वर्तते चेत् तदानीम् एतस्य इति वक्तुं शक्यते तदपि न वक्तुं शक्यते गुणरूपेण वक्तुं शक्यते नित्यभेदरूपेण वक्तुं शक्यते भेदः एव नास्ति यतोहि विद्यमानम् एकमेव अतः चैतन्यात्मा यद्वर्तते तद्याथात्म्यसाक्षात्कारात् नाम नित्यचैतन्यरूपेण विद्यमानस्य तस्य एकस्य साक्षात्कारात् अज्ञानं निवृत्तं भवति इति खलु उच्यते साक्षात्कारः परमपुरुषस्य भवति चेत् एकस्य भवति चेत् नित्यस्य भवति चेत् भेदः निवृत्तो भवति यदि परमार्थस्तरे वर्तते भेदः निवृत्तः तर्हि अध्यात्मं आत्मतत्त्वस्य उपदेशं कः करोति कस्मै करोति यतोहि अध्यात्मोपदेशसन्दर्भः इति चेत् इदानीमेव खलु भवति अतः अज्ञानकृतभेददर्शनं तन्मूल उपदेशादिव्यवहाराश्च न संगच्छन्ते इत्येवं रूपेण यत् शास्त्रारम्भमूले एव घातमाः विरोधमाः किमयं भगवान् स्वेन ज्ञातमर्थमुपदिशति उत अज्ञातं भगवान् उपदिशति कस्मै उपदिशति प्रपञ्चाय उपदिशति ज्ञातमर्थमुपदिशति उत अज्ञातं ज्ञातमपि साक्षात्कृतम् अथवा श्रुतमात्रम् उभयत्रापि तदज्ञानं निवृत्तं यत् अनिवृत्तं उभयत्रापि तदज्ञानं निवृत्तं वा अनिवृत्तं वा तन्निवृत्तावपि तत्कार्यभेदभ्रमः निवर्तते उत न अज्ञानं निवृत्तं चेत् तत्कार्यभेदभ्रमः निवृत्तः उत न इति विकल्पमभिप्रेत्य साक्षात्कारात् अज्ञानतत्कार्यनिवृत्तिपक्षे दूषणमाह यत् साक्षात्कारात् अज्ञानस्य निवृत्तिर्भवति परमपुरुषसाक्षात्कारात् साक्षात्कृतमपि अथवा श्रुतं वा इति चेत् श्रुतं न साक्षात्कृतं चेत् तदज्ञानं निवृत्तं भवति परब्रह्म साक्षात्कृतं चेत् तदज्ञानं निवृत्तं भवति परब्रह्म साक्षात्कृतम् अज्ञानं निवृत्तं तर्हि उपदेशः कुत्र शास्त्राध्ययनं कुत्र कः उपदिशति कः शृणोति अतः वदति दूषणमाह परमपुरुषस्य इति क्षेत्रज्ञस्य हि अपरमार्थदृष्टिः स्यादिति भावः परमपुरुषस्य इति परमपुरुषः खलु तत्कृते तु अपरमार्थं नास्ति क्षेत्रज्ञस्य तु अपरमार्थदृष्टिः अस्ति परमपुरुषस्य तु परमार्थदृष्टिः एव सर्वदा अतः अपरमार्थदृष्टिः स्यादिति भावः निर्विशेषेत्यादि निर्विशेषत्वं सजातीय विजातीय स्वगतभेदराहित्यं तदेव निर्विशेषः निर्गतं विशेषणं यस्मात् तत् तत्र कोऽर्थः इति चेत् भेदः एकोऽपि नास्ति कीदृशः भेदः सजातीयभेदोऽपि नास्ति विजातीयभेदोऽपि नास्ति स्वगतभेदोऽपि नास्ति स्वयम् इति वक्तुम् अन्यस्मात् भिन्नमिति वक्तव्यं खलु तदपि नास्ति तत्र अतः सजातीय विजातीय स्वगतभेदरहितत्वमेव निर्विशेषत्वं तादृशं निर्विशेषं परं ब्रह्म तत्कीदृशं कूटस्थं कूटे स्थितं कूटस्थं कूटस्थमिति चेत् समुदितरूपेण विशिष्टम् इत्यपि वक्तुं न शक्यते
सर्वस्यापि कार्यस्य मूलरूपेण विद्यमानं कूटे स्थितम् इत्यर्थः। मायानिविष्टत्वं कूटस्थत्वं नाम मायानिविष्टत्वं तस्य एकरीत्या प्रकृतिरूपेणापि अवस्थानं तस्यैव चेतनरूपेणापि अवस्थानं तस्यैव तदीयवृत्तित्वं कथमिति चेत् इत्थम् एवम् इति वक्तुं न शक्यते। तदेकं मायिकं स्वरूपम् एवं रूपेण वर्तते इति वक्तुमपि न शक्यते। तादृशं तदीयम् एकस्वरूपत्वं विशिष्य वक्तुमपि न शक्यते, दर्शयितुमपि न शक्यते, अनुभोक्तुमपि न शक्यते। तादृशरूपेण विद्यमानम् इदं साधारण्यं निर्विकारत्वं वा तदीयं स्वरूपं विकाररहितं स्वरूपं निर्गतः विकारः यस्मात् सः निर्विकारः। विकारो अस्ति चेत् भेदो अस्ति इत्यर्थः। विकार एव नास्ति, एकरूपेण वर्तते, अतः साधारणः। भिन्नरूपत्वम् अद्य एकरीत्या, मध्याह्ने एकरीत्या, रात्रौ एकरीत्या चेत् तदानीं साधारणत्वं नास्ति, भिन्नरूपत्वं भवति। तत्तु साधारणरूपेण केवलं चिन्मात्ररूपेण विद्यमानं तत् स्वयम् अविक्रियमाणस्य निर्विकारत्वं वा स्वयम् अविक्रियमाणस्यापि कूटस्य यथा स्वसंसर्गिणाम् अयः प्रभृतीनां विकारहेतुत्वं तद्वत् कूटस्य यथा संसर्गिणाम् अयः प्रभृतीनां विकारहेतुत्वं तद्वत् स्वयम् अविक्रियमाणस्यापि अन्यस्य विकारहेतुः। जलम् एकत्र भवति, जले विकारो न भवति, जलसम्बन्धी वस्तु यद्वर्तते तद्विकारं प्राप्नोति। तदानीं कूटस्य वृत्त्या अन्यस्य विकारो जायते, अस्य विकारस्तु न भवति। स्वयम् अविक्रियमाणं सत् अन्येषां विकारहेतुत्वं विकारे कारणं भवति। नाम परं ब्रह्मतत्त्वं मिथ्याकारकं स्वयम् अविक्रियमाणं विकारमेव न प्राप्नोति, अन्यस्य विकारहेतुः भवति। नाम भेदः यदा भवति, अपारमार्थिकस्थितिः यदा भवति, तदानीं तत्कृते विकारस्य कृते इदं कारणं भवति। अतः कूटस्थमिदं संवर्ग यथा अयः प्रभृतीनां विकारहेतु, अयः चेत् लोहः, तेषां विकारहेतुत्वं यथा भवति तथा तत एव नित्यत्वं कालानवच्छिन्नत्वं। कुत्रापि विकारो न भवति, एकरीत्या भवति। अतः एतत् सर्वदा विद्यमानं। विकारो यस्य तस्यैव अनित्यत्वं, विकारो यस्य नास्ति सः नित्यः भवति इत्यर्थः इति। अतः कालानवच्छिन्नत्वमेव नित्यत्वं, कालेन अवच्छिन्नो न भवति, सीमितो न भवति। अतः यथार्थरूपेण विद्यमानं तदेव। यस्य विकारः सः न भवति, यस्य अविकारः सः नित्यो भवति। यः नित्यः सः कालानवच्छिन्नः, यः कालानवच्छिन्नः सः एव यथार्थः, अन्यः सर्वोऽपि अयथार्थः। तादृशं याथात्म्यम् अस्य चिन्मात्रस्वरूपत्वम् इत्यर्थः। उक्तप्रकारं याथात्म्यं सर्वं परपक्षखण्डनं करोति। परपक्षस्य स्वरूपं तदेव परब्रह्म, तस्मादिदमित्युच्यते चेत् तदेव खलु वदन्ति अत्र। तादृशं परं ब्रह्म तत्कार्यतया अज्ञानकृतभेददर्शनम् इति खलु भवति। तदानीं तादृशचिन्मात्रपरब्रह्ममूल उपदेशव्यवहारः न एकमेव अस्ति चेत्, अन्यत् नास्त्येव इति चेत् तर्हि कम् उपदिशति तत् परब्रह्म? नाम लोके शास्त्रस्य आरम्भोऽपि न अभूत् इत्यर्थः, न भवितुमर्हति इत्यर्थः।
स्वयं मुक्तस्वरूपं चेत् कमुपदिशति तत्? एवञ्च निर्विशेषं तत् विशेषो नास्ति। उपदिशति चेत् उपदेश्यत्वम् उपदेशयोग्यत्वं तस्मिन् अस्ति इत्येवं रूपेण एकं विशेषणम् आयाति, तदपि नास्ति। अतः याथात्म्यम् उक्तप्रकारं यद् अयथा साक्षात्कारो अस्मदादीनामपि परैरभ्युपगतः इति तद्व्युदासाय याथात्म्यसाक्षात्कारोक्तिः। नाम अस्मत्कृते अयथात्म्यसाक्षात्कारो अस्ति, यथार्थरूपेण वयम् अस्मान् न जानीमः, भिन्नभिन्नरीत्या जानीमः, परन्तु परमपुरुषस्य कृते अयथात्म्यसाक्षात्कारः एव नास्ति। वर्तते चेत् यथा याथात्म्यसाक्षात्कारः एव, यतोहि तदीयं स्वरूपम् एकमेव। अस्माकं तु विकारो अस्ति, अतः अयथात्म्यसाक्षात्कारः भवति, परन्तु तस्य विकारः एव नास्ति खलु, निर्विकारं खलु, अतः तस्य अयथात्म्यसाक्षात्कारः एव नास्ति। अतः याथात्म्यसाक्षात्कारोक्तिः। अज्ञानम् अविद्या अज्ञान तत्कृतकार्यः इति उच्यते खलु, तत्कार्यतया इति। अज्ञानम् अविद्या तत्कार्यः भेदभ्रमः, नाम अहं त्वम् इत्यादि भ्रमः। आदिशब्देन अनुष्ठापनादि गृह्यते। तत्र अज्ञानकृतकार्यभेदः इति चेत् तत्र आदिशब्दे तत्कार्यो भेदः इति चेत् आदिशब्देन अहम् अनुतिष्ठामि, सः अनुतिष्ठति, एषः गच्छति आगच्छति इत्यादि सर्वमपि स्वीकर्तुं शक्यते। तदेव नास्ति चेत् तदनन्तरम् उपदेशव्यवहारः। उपदेशादिव्यवहारो हि उपदेश्यार्थ तद्वाचक उपदेश्यार्थ तद्वाचक अधिकारी शिष्याचार्य प्रयोजन भेदादि नानाविध भेद दर्शनमूलः। उपदेशव्यवहारः इति चेत् किं भवति? उपदेशः इति काचन क्रिया भवेत्, उपदेश्यः कश्चन विषयो भवेत्, उपदेष्टा कश्चित् भवेत्, उपदेशस्वीकर्ता परो भवेत्, उपदेश्यमाणाः विचाराः भवेयुः, उपविषयः पूर्वविषयः मध्यविषयः उपसंहारः इति सर्वोऽपि भवेत्। उपदेशस्य कृते एकं स्थानमपेक्षितम्। उपदेशस्य प्रयोजनं किम् इत्येवं रूपेण स्यात्। यत् तत्र कश्चन आचार्यो भवेत्, शिष्यो भवेत्, अधिकारी भवेत्, वाचकः अर्थः भवेत्, वाच्यः अर्थः भवेत् इति विविधभेददर्शनमूलः एव उपदेशादिव्यवहारः। अभेदकार्यत्वेन रूपेण विद्यमानः परमपुरुषस्य परस्तात् एतादृशभेददर्शनमूलः उपदेशव्यवहारः न सम्भवत्येव। अतः श्रीकृष्णः परमपुरुषः परं ब्रह्म अर्जुनाय उपदिशति इत्येव न सम्भवति, वक्तुमेव न शक्यते। श्रुत्या परमपुरुषः स्वकीयं स्वीयम् अध्यात्मतत्त्वम् उपदेशपरम्परया अनुगृह्णाति इत्यपि वक्तुं न शक्यते। अतः भेददर्शनञ्च अज्ञानेनैव कृतमिति त्वन्मतं। भेददर्शनं चेत् अज्ञाने कृतमेव, परं ब्रह्म तु अज्ञानं नास्ति, यद् अज्ञानकृतमिति त्वन्मतं। ततश्च अज्ञानकार्यनिवृत्तौ कथं तत्कार्यपरम्परानुवृत्तिः। अज्ञानकार्यनिवृत्तं चेत् परब्रह्म कृते तन्नास्ति, तन्निवृत्तमेव। अतः तस्मात् उपदेशः एव शास्त्रारम्भः एव न भवति। तत्कार्यपरम्परानुवृत्तिः अनुवृत्ति कथं तत्कार्यपरम्परानुवृत्तिरिति व्याघात अपसिद्धान्त शास्त्र अनारंभ इदं व्याघातः दोषः, अपसिद्धान्तः दोषः, एवं शास्त्र अनारम्भः दोषः, उपदेश अभावः, उपदेश नैष्फल्यम्, उपदेशं फलमपि न भवति, उपदेशस्य केवलं परिश्रमत्वमेव, परिश्रमश्रुतिविरोधः,
एवञ्च श्रुति उपदिशति इत्येवं रूपेण खलु उच्यते तस्यापि विरोधः श्रुतिविरोधः इत्यादि दोषशतम् उन्मिषेत् दोषशतम् अत्र समागतं भवेत् अतः एतादृश अनेकदोष उपपत्तिप्रसङ्गः अनिवार्यरूपेण तन्मते भवति शाङ्करादिपक्षे अतः तत्पक्ष अनुसरणं सर्वथा दुश्शकं न कर्तुं शक्यते अतः अग्रे पुनः अथ इत्यादिना परमपुरुषस्य अधिगत अद्वैतज्ञानस्य बाधितानुवृत्तिरूपमिदं भेद अस्तु उपदेशानुपपत्त्यादिप्रसक्तिर्भवति अतः अनुवृत्तिरस्ति परन्तु बाधितानुवृत्तिः बाधितमेव भवति तथापि अनुवर्तते तस्य कृते एव बाधित अनुवृत्तिः सः अपि नास्ति अहमपि नास्मि उपदेष्टापि नास्ति नास्तीति ज्ञात्वापि सः उपदिशति अहं शृणोमि अहमनुवर्ते बाधितं सत् अनुवर्तते इति किमर्थं न स्यात् इति इदं सभै शास्त्रं मिथ्याकारकं नास्ति बाधितं तत् सत्यपि शास्त्रमनुवर्तते प्रवृत्तं भवति भवान् नास्ति अहमपि नास्मि तथापि अहं वदामि भवान् शृणोति सः आदिशति एषः करोति बाधितं सत् अनुवर्तते बाधितमिति ज्ञायते चेदपि अनुवृत्तिर्भवति प्रपञ्चः मिथ्या तेन किमपि प्रयोजनं नास्ति अहमपि केवलं भोजनादिकं कृत्वा शरीरादिकं वर्धितं करोमि परन्तु अग्रे तु एतत् शीलितमेव भवति तथापि अहं भोजनादिकं न करोमि वा करोमि खलु बाधबुद्धिः अस्ति चेदपि प्रवृत्तो भवामि अनुवर्तो भवामि एवं बाधितमेव अनुवर्तते प्रपञ्चमिथ्या इत्येव जानाति तथापि प्रपञ्चे प्रवृत्तो भवति पत्नीपुत्रादिकं नास्ति इति जानाति तथापि पत्नीपुत्रादिषु प्रवृत्तो भवति इति बाधितानुवृत्तिरूपमेव इदं प्रपञ्चादिकं निखिलमपि भेदादिकं भेददर्शनादिकम् इत्येवं रूपेण स्वीक्रियते चेत् को दोषः इति पुनः समागते सति तदानीं बाधितानुवृत्तौ को दोषः इति तदपि दर्शयन्ति तत्कथमिति अग्रिमे वर्गे आलोकयामः श्रीमते रामानुजाय नमः।